नमस्ते प्रिय प्रेक्षक अत्र श्रीमद मेल्पत्तूर् नारायण भट्टपादेन विरचितात् श्रीमन्नारायणीयात् अजामिलोपाख्यानम् इति 22तम दशकात् समुद्धृतः 7मः श्लोकः अहमत्र पठामि। श्रुतिस्मृतिभ्यां विहिता व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्दसेवादु निकृन्दति द्वयीम् इति प्रभो त्वत्पुरुषा बभाषिरे। अथ श्लोकस्य पदच्छेदः। श्रुतिस्मृतिभ्यां विहिताः व्रतादयः पुनन्ति पापं न लुनन्ति वासनाम् अनन्दसेवा तु निकृन्दति द्वयीम् इति प्रभो त्वत्पुरुषाः बभाषिरे। अथ अन्वयः। श्रुतिस्मृतिभ्यां विहिताः व्रतादयः पापं पुनन्ति वासनां न लुनन्ति अनन्दसेवादु द्वयीं निकृन्दति इति हे प्रभो त्वत्पुरुषाः बभाषिरे। अन्ते सारांशश्च। भो प्रभो भवत्पार्षदाः यमकिङ्करान् प्रति इत्थम् अवदन्। वेदपुराणेषु निश्चिताः व्रताचाराः पापम् अपाकुर्वन्ति किन्तु पापवासनां न नाशयन्ति। भगवत्सेवा तु पापं पापवासनां च नाशयितुं पर्याप्ताः भवन्ति इति विष्णुपार्षदाः अवदन्। धन्यवादः।